ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अथ नवमोऽध्यायः। अथ नवमोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं तु ते गुह्यतमम्। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं। ज्ञानं विज्ञानसहितं। यज्ञात्वा मोक्ष्यसे शुभात्। यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यम्। प्रत्यक्षावगमं धर्म्यम्। सुसुखं कर्तुमव्ययम्। सुसुखं कर्तुमव्ययम्। अश्रद्दधानाः पुरुषा। अश्रद्दधानाः पुरुषा। धर्मस्यास्य परन्तप। धर्मस्यास्य परन्तप। अप्राप्य मां निवर्तन्ते। अप्राप्य मां निवर्तन्ते। मृत्युसंसारवर्त्मनि। मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं। मया ततमिदं सर्वं। जगदव्यक्तमूर्तिना। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। मत्स्थानि सर्वभूतानि। न चाहं तेष्वस्थितः। न चाहं तेष्वस्थितः। न च मत्स्थानि भूतानि। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो। भूतभृन्न च भूतस्थो। ममात्मा भूतभावनः। ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं। यथाकाशस्थितो नित्यं। वायुः सर्वत्र गो महान्। वायुः सर्वत्र गो महान्। तथा सर्वाणि भूतानि। तथा सर्वाणि भूतानि। मत्स्थानीत्युपधारय। मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय। सर्वभूतानि कौन्तेय। प्रकृतिं यान्ति मामिकाम्। प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि। कल्पक्षये पुनस्तानि। कल्पादौ विसृजाम्यहम्। कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य। प्रकृतिं स्वामवष्टभ्य। विसृजामि पुनः पुनः। विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम्। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि। न च मां तानि कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। उदासीनवदासीनम्। उदासीनवदासीनम्। असक्तं तेषु कर्मसु। असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिस्। मयाध्यक्षेण प्रकृतिस्। सूयते सचराचरम्। सूयते सचराचरम्। हेतुनानेन कौन्तेय। हेतुनानेन कौन्तेय। जगद्विपरिवर्तते। जगद्विपरिवर्तते। अवजानन्ति मां मूढा। अवजानन्ति मां मूढा। मानुषीं तनुमाश्रितम्। मानुषीं तनुमाश्रितम्। परं भावमजानन्तो। परं भावमजानन्तो। मम भूतमहेश्वरम्। मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो। मोघाशा मोघकर्माणो। मोघज्ञानाविचेतसः। मोघज्ञानाविचेतसः। राक्षसीमासुरीं चैव। राक्षसीमासुरीं चैव। प्रकृतिं मोहिनीं श्रिताः। प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ। महात्मानस्तु मां पार्थ। दैवीं प्रकृतिमाश्रिताः। दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो। भजन्त्यनन्यमनसो। ज्ञात्वा भूतादिमव्ययम्। ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां। सततं कीर्तयन्तो मां। यतन्तश्च दृढव्रताः। यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या। नमस्यन्तश्च मां भक्त्या। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये। ज्ञानयज्ञेन चाप्यन्ये। यजन्तो मामुपासते। यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन। एकत्वेन पृथक्त्वेन। बहुधा विश्वतो मुखम्। बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञस्। अहं क्रतुरहं यज्ञस्। स्वधाहमहमौषधम्। स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्यम्। मन्त्रोऽहमहमेवाज्यम्। अहमग्निरहं हुतम्। अहमग्निरहं हुतम्। पिताहमस्य जगतो। पिताहमस्य जगतो। माता धाता पितामहः। माता धाता पितामहः। वेद्यं पवित्रमोङ्कार। वेद्यं पवित्रमोङ्कार। ऋक्सामयजुरेव च। ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। प्रभवः प्रलयस्थानं। निधानं बीजमव्ययम्। निधानं बीजमव्ययम्। तपाम्यहमहं वर्षन्। तपाम्यहमहं वर्षन्। निगृह्णाम्युत्सृजामि च। निगृह्णाम्युत्सृजामि च। अमृतं चैव मृत्युश्च। अमृतं चैव मृत्युश्च। सदसच्चाहमर्जुन। सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः पूतपापा। त्रैविद्या मां सोमपाः पूतपापा। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकम्। ते पुण्यमासाद्य सुरेन्द्रलोकम्। अश्नन्ति दिव्यान् दिवि देव भोगान्। अश्नन्ति दिव्यान् दिवि देव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालम्। ते तं भुक्त्वा स्वर्गलोकं विशालम्। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रयी धर्ममनुप्रपन्ना। एवं त्रयी धर्ममनुप्रपन्ना। गता गतं कामकामा लभन्ते। गता गतं कामकामा लभन्ते। अनन्याश्चिन्तयन्तो मां। अनन्याश्चिन्तयन्तो मां। ये जनाः पर्युपासते। ये जनाः पर्युपासते। तेषां नित्याभियुक्तानां। तेषां नित्याभियुक्तानां। योगक्षेमं वहाम्यहम्। योगक्षेमं वहाम्यहम्। येऽप्यन्यदेवता भक्ता। येऽप्यन्यदेवता भक्ता। यजन्ते श्रद्धयान्विताः। यजन्ते श्रद्धयान्विताः। तेऽपि मामेव कौन्तेय। तेऽपि मामेव कौन्तेय। यजन्त्यविधिपूर्वकम्। यजन्त्यविधिपूर्वकम्। अहं हि सर्वयज्ञानां। अहं हि सर्वयज्ञानां। भोक्ता च प्रभुरेव च। भोक्ता च प्रभुरेव च। न तु मामभिजानन्ति। न तु मामभिजानन्ति। तत्त्वेनातश्च्यवन्ति ते। तत्त्वेनातश्च्यवन्ति ते। यान्ति देवव्रता देवान्। यान्ति देवव्रता देवान्। पितॄन् यान्ति पितृव्रताः। पितॄन् यान्ति पितृव्रताः। भूतानि यान्ति भूतेज्या। भूतानि यान्ति भूतेज्या। यान्ति मद्याजिनोऽपि माम्। यान्ति मद्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं। पत्रं पुष्पं फलं तोयं। यो मे भक्त्या प्रयच्छति। यो मे भक्त्या प्रयच्छति। तदहं भक्त्युपहृतम्। तदहं भक्त्युपहृतम्। अश्नामि प्रयतात्मनः। अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि। यत्करोषि यदश्नासि। यज्जुहोषि ददासि यत्। यज्जुहोषि ददासि यत्। यत्तपस्यसि कौन्तेय। यत्तपस्यसि कौन्तेय। तत्कुरुष्व मदर्पणम्। तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवम्। शुभाशुभफलैरेवम्। मोक्ष्यसे कर्मबन्धनैः। मोक्ष्यसे कर्मबन्धनैः। सन्न्यासयोगयुक्तात्मा। सन्न्यासयोगयुक्तात्मा। विमुक्तो मामुपैष्यसि। विमुक्तो मामुपैष्यसि। समोऽहं सर्वभूतेषु। समोऽहं सर्वभूतेषु। न मे द्वेष्योऽस्ति न प्रियः। न मे द्वेष्योऽस्ति न प्रियः। ये भजन्ति तु मां भक्त्या। ये भजन्ति तु मां भक्त्या। मयि ते तेषु चाप्यहम्। मयि ते तेषु चाप्यहम्। अपि चेत् सुदुराचारो। अपि चेत् सुदुराचारो। भजते मामनन्यभाक्। भजते मामनन्यभाक्। साधुरेव समन्तव्यस्। साधुरेव समन्तव्यस्। सम्यग् व्यवसितो हि सः। सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा। क्षिप्रं भवति धर्मात्मा। शश्वच्छान्तिं निगच्छति। शश्वच्छान्तिं निगच्छति। कौन्तेय प्रतिजानीहि। कौन्तेय प्रतिजानीहि। न मे भक्तः प्रणश्यति। न मे भक्तः प्रणश्यति। मां हि पार्थव्यपाश्रित्य। मां हि पार्थव्यपाश्रित्य। येऽपि स्युः पापयोनयः। येऽपि स्युः पापयोनयः। स्त्रियो वैश्यास्तथा शूद्रास्। स्त्रियो वैश्यास्तथा शूद्रास्। तेऽपि यान्ति परां गतिम्। तेऽपि यान्ति परां गतिम्। किं पुनर्ब्राह्मणाः पुण्या। किं पुनर्ब्राह्मणाः पुण्या। भक्ता राजर्षयस्तथा। भक्ता राजर्षयस्तथा। अनित्यमसुखं लोकम्। अनित्यमसुखं लोकम्। इमं प्राप्य भजस्व माम्। इमं प्राप्य भजस्व माम्। मन्मना भव मद्भक्तो। मन्मना भव मद्भक्तो। मद्याजी मां नमस्कुरु। मद्याजी मां नमस्कुरु। मामे वैष्यसि युक्त्वैवम्। मामे वैष्यसि युक्त्वैवम्। आत्मानं मत्परायणः। आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। नवमोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णार्पणमस्तु। हरये नमः। हरये नमः। हरये नमः। हरये नमः। हरये नमः। हरये नमः।